श्रीगुरुभ्यो नमः। हरि ओम्। आगमार्थं तु देवानां रक्षतां कुरु घण्टार्वं नित्यं देवताह्वादलाञ्छनम् एष रक्षोहर श्रीमान् सर्वासुरविनाशनः अनेन घण्टामभ्यर्थवादयेत्तां मनोहरं देहो देवालयः प्रोक्तो जीवो देवस्वदाशिवः यजेदज्ञानजन्माद्यं सोऽहं भावेन पूजयेत् उत्तप्तोज्ज्वलकाञ्चनेररचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकवित्तिका विलसिते स्तम्भैश्चैमेषुभैः दानीश्चामररत्नराजकृतैः शोभाभिर्मण्डितैः तत्रान्यैरविचित्रशङ्खधवलैः प्रोद्भासते स्वस्तिकैः मुक्ताजातं ब्रमण्टपयुदेवज्रैश्चोपानकैः नानारत्नविरमृतैश्च कलशैरत्यन्तरोमावहं माणिक्योज्ज्वलदीपदीप्तिरजते लक्ष्मीविलासात्मनं ध्यायेन्मण्डपवर्तनेषु कलशै एव विदं साधकः मण्डपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओं पूर्वद्वारे द्वारश्रीर्महाधात्रैर्मविधात्रैर्मः दक्षिणद्वारे द्वारश्रीर्महाचण्डार्मः प्रचण्डार्मः पश्चिमद्वारे द्वारश्रीर्महाजजायमविजयार्मः उत्तरद्वारे द्वारश्रीर्महाशङ्खनिधजैर्मः पुष्पनिधजैर्मः द्वारपालकपूजां समर्पयामि। ओं ह्रीं परमात्मात्यशेरगुरुपारम्पर्यक्रमेण गुरुपादाम्बुजं यावत्तावत् प्रणोमि आसनं दर्श्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कूर्मो देवता आसने विनियोगः पृथ्वीत्वया धृता लोकादेवित्वं विष्णुना धृता पञ्चधारयमान् देवी पवित्रं गुरुजासनं कूर्मासनाय नमः। अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन शन्धुर्वाचला तीक्ष्णदमष्ट्रमहाकाया कल्पान्ततः नोपमा भैरवाय नमस्तुभ्यमनुज्ञां धातुमर्हसि अपक्रामन्तो भूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकर्मसमारभे। ओं क्षं लं लं यम् अस्त्राय फट्। ओं गुङ्गुरुभ्यो नमः। गङ्गणप्रदये नमः। दुर्गाजी नमः। क्षं क्षेत्रमालाय नमः। संसरस्वती नमः। पं परमात्मने नमः। प्रणवस्य परब्रह्म ऋषिः गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः। ओं भूः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यम्। ओमापो ज्योतिर्होपदं ब्रह्मभूर्भुवस्वरोम्। ओं नमो नारायणाय। गङ्गाद्या सर्वतीर्था सन्निहिता सन्तु श्रीगङ्गे श्रीभागीरथि तच्छञ्जोनावृणीमहे गातुं यज्ञाय गातुं यज्ञपतयरीवे स्वस्तिरस्मानुषेभ्यः ऊर्ध्वञ्जि गातु भेषजं छन्नो अस्तु द्विपदे एषं चतुष्पदे। ओं शान्तिः आत्मशरीरशुद्धिरस्तु। कलशार्चनं करिष्ये। कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाहिताः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणास्पदाः कुक्षुसागराः सर्वे सप्तद्वीपावसुन्दराः ऋग्वेदोऽथ यजुर्वेदसामवेदो ह्यधर्मणः अङ्गैश्च शिखिराः सर्वे कलशं समाहिताः अत्र गायत्री सावित्री शान्तिपुष्टिकरी तथा आयान्तु मम देहस्य सर्वदक्षिणकारकाः सर्वे समुद्राश्रितस्तीर्थानि जलधारदाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कलशदेवताभ्यो नमः। ध्यान आवाहनादि षोडशोपचारपूजा समर्पयामि। ओं शुक्लाम्बरधरं विष्णुं षट्कों स्वदक्षिणदिग्भागे भूमौ चतुस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधारं शङ्खन्निधाय ओं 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 इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नरषीभव ठम्ममृतीभव शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्यायुद्भये पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात् पाञ्चजन्यायुद्भये पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात् पाञ्चजन्यायुद्भये पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात्। शङ्खतीर्थं कलशोदके निक्षिप्य देवस्य मूर्ध्नस्त्रिः प्रोक्ष्य पूजोपकरणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यस्य सन्तोषं भ्रापितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यायुधं दहेत्। आत्मने नमः। अन्तरात्मने परमात्मने नमः। गन्धपुष्पाक्षत धूपदीपनैवेद्य नमस्कारादि सर्वोपचारपूजा समर्पयामि। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे करिष्यमाणकर्मणः निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये। भो दीपदीपरूपस्त्वं कर्मसाख्यैः विघ्नगतः यावत् कर्मसमाप्तिः स्यात् तावत् त्वं सुस्थिरो भव। दीपाधारयन्त्रार्वः महालक्ष्मी नमः। हस्ते दूर्वाक्षितान् गृहीत्वा गणपतिं ध्यायेत्। ओं गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः श्रीसादरम्। ओं भूर्भुवस्वरों श्रीमन्महागणाधीश्वरम् आवाहयामि। आवाहितमहागणाधीश्वरार्वः नवशक्तिपूजां करिष्ये। ओं देवराजीमा ज्वालिनीमा नन्दाजीमा भोगदाजीमा कामरूपिणीमा उग्राजीमा तेजोत्तीर्मा सत्याजीमा विघ्नाशनीर्मः नवशक्तिपूजां समर्पयामि। ओं नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगवत्मपीठात्मने नमः। सुवर्णपीठं कल्पयामि स्वात्मसमस्तपदं शुद्धं त्वामध्यगणनायक अरण्याभिवहव्याशं मूर्त्या वावाहयाम्यहम्। ओं भूर्भुवस्वरों सशक्तिसाङ्गसायुधसमाहर सपरिवार सर्वालङ्कारभूषित श्रीमन्महागणाधीश्वरान् भूर्भुवस्वरों आवाहयामि।
आवाहितो भव संस्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवगुण्ठितो भव अमृतीकृणो भव व्याप्तो भव सुप्रसन्नवरदो भव क्षमस्व सान्निध्यं गुरु ओम एकदन्ताज्ञे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् इदमर्घ्यमिदमर्घ्यं गणकर्षिः नितर्गायत्री छन्दः श्रीमहागणपतिर्देवता दां हृदयाद्भागीं श्रुते स्वाहा गुं शिखा विडगं कवचाहं गुं देवतावडगः अस्त्राजभळे भूर्भुवस्वरोमितिक्मन्दः ध्यानं रक्तोर्क्ताङ्गरागां शुककुसुमैतस्मृष्णबौलिः नेत्रैरुक्तशिबिर्वामनगरतनो बीजपुरात्नासः हस्ताग्रगप्तमाशाङ्कुशरदवरदो नागभक्त्रोऽखिभूषो देवः पद्मासनो भवतु नतसुरो भूतजय विघ्ननादः ॐ आं ह्रीं क्रों जालालवर्तो हंसस्वहं महागणाधीश्वस्य प्राणः प्राणः महागणाधीश्वस्य जीवः सिद्धः महागणाधीश्वस्य सर्वेन्द्रियाणि वाङ्मनश्चक्षुश्रोत्रैष्वाघ्राणप्राणाः इहीवागत्य स्वस्ति सुखं जलन्तिष्ठन्तु स्वाहा लं पृथिव्यात्मनैर्मगन्धं प्यामि आकाशात्मनैर्मा पुष्पं प्यामि वायुवात्मनैर्मः धूपं प्यामि ठममृतात्मनैर्मः नैवेद्यं प्यामि संसोमात्मनैर्मः ताम्बूलं समर्प्यामि गन्धारि पञ्चोपचारि सम्पूज्य सकलाराधनैस्वर्तितमस्तु द्वादशनाम पूजां करिष्ये सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः द्वादशनाम पूजां समर्पयामि धूपमाघ्रापयामि ॐ वनस्पतिरसोत्पन्नो गन्धाढ्यो धूप उत्तमः आघ्रे च सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूरसि धूर्वन्तं धूर्वजं धूर्वामः धूपमाघ्रापयामि महागणाधीश्वराय धूपमाघ्रापयामि साध्यं परिवर्तनयुक्तं मन्दिरः योजितं मया दीपं ग्रहाणदेश त्रैलोक्यविरावः दीपं दर्शयामि नैवेद्यार्थे ओम विश्वामित्रऋषिः गायत्री छन्दस्विदादेवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहेधि योजो प्रवर्यातठम् अमृती भव सत्यं त्वर्तेन परिषञ्जामि महागणपतये नैवेद्यार्थे इदं कदलीफलन्दमहानैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतो भस्मपति स्वाहा ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ओम ब्रह्मणे स्वाहा कृपया प्ररक्षितां देवद्य अमृतपानीयं समर्पयामि समर्पित कदलीफलन्दमहानैवेद्यं विसर्जयामि तृप्तिरस्तु कुम्भोदरार्मः तृप्तिरस्तु सकलाराधनैस्वर्चितमस्तु ओम क्षेत्रस्याधिपतिं प्रार्थयेत् क्षेत्रस्य पतिना विजगं हितेन विजामसि दामश्वं पोषयित्वासरो वृणातीर्षे क्षेत्रमालाय नमः वास्तो अष्पते प्रतिजानीह्यस्मान् स्वापेशो अनमीवो भवानः यत्त्वेभे प्रतिदन्नो जुहस्वहन् एतद्विपदेशं जुषुपदे अमीवः वास्तो अष्पते विश्वारूपाण्याविशन् सखा आसुषेव एदनः गणपतिक्षेत्रपाल वास्तोष्पतिभ्यां नमः प्रार्थयामि नमस्करोमि हिरण्यगर्भस्समवर्तनाग्रे भूतस्य जातः पुत्रेक आसीत् सदाधार पृथिवीं यामुदेवाङ्गस्मै देवाय हविषा विधेमा सुवर्णपुष्पदक्षिणां समर्पयामि ॐ निर्विघ्नैर्प्रतिमाप्त्यर्थं सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदष्टविकटो विघ्नादो गणाधिपः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः द्वादशीतानि नामानि यः पठेषु प्रियानपि विद्यारम्भे विवाहेषु प्रवेशे निर्गमेऽर्थः सङ्ग्रामे सर्वकार्येषु विघ्नस्य निरायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे ॐ स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनशकवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवादिषष्टिसंवत्सराणां मध्ये क्रोधिनामसंवत्सरस्य दक्षिणाजने वर्षऋतौ श्रावणमासे शुक्लपक्षे अद्य तृतीयायां तिथौ वासरस्तु चतुर्थ्यायां तिथौ वासरस्तु बृहस्पतिवासरयुक्तायां शुभवार शुभयोग शुभकरण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषण विशिष्टायां शुभतिथौ मम उपात्तुर्विदक्षेद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासरया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्मविशेषण इदानीन्तनमनुष्ये द्विजन्मविशेषं प्राप्तवतोः सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्म प्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे
यौवने वार्धकेषु च जाग्रत्स्वप्नसुप्त्यवस्थासु मनोवाक्काय कर्मेन्द्रिय ज्ञानेन्द्रिय व्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्ताजाः शरणागताजाः प्रप्राजिताजाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेद धान्यतोऽप्यपुरुस्तेय शूद्रप्रेष्यत्व अंत्यहीन सख्य सुतत्यागदार विक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुर भाषण क्षेत्रहरणादि आतताजित्वदोष परिहारार्थम दत्तापहरण प्रेष्यत्व विघातन परवंचन परनिंदन परधन परदारापहरण मांसादि निषिद्ध भक्षण निमित्तानां गार्हस्थ्य पंचमहायज्ञादि अकर्ण निमित्तानां महापातकानां उपपातकानां समपातकानां संकलीकरणानां मलिनीकरणानां अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानाम् अज्ञानतश्चाभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसारसिद्ध्यर्थं आदित्यात्मक श्रीरुद्रप्रसारसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्त रोगपीडपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थं इष्टदेवता कुलदेवता प्रसारसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशय फलसिद्ध्यर्थं परेः कृत क्रियमाण करिष्यमाण सकल मंत्र तंत्र यंत्र औषध विषचूर्ण प्रयोग कृत्या जनित सकल उपद्रवशान्त्यर्थं आध्यात्मिक आदिदैविक आदिभौतिक नवनवजनित तापत्रय निवर्त्यर्थं गृहे वसदां विपदां चतुष्पदां च नीरोग्य शतायुष्यसिद्ध्यर्थं पुत्र पौत्र धन धान्य तेजो लक्ष्म्यादि सकल संपत् समृद्ध्यर्थं श्री बसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं श्री क्षेत्रे संकल्पित जीर्णोद्धार कार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्री बसवेश्वरस्य पूर्ण अनुग्रह प्रसारसिद्ध्यर्थं श्री परमेश्वर प्रीत्यर्थं आचार्य द्वारा अतिरुद्र महायाग महाप्रायश्चित मंगल शिवाराधनं कर्म करिष्ये आचार्य द्वारा कारयिष्ये निर्विघ्नेन परिसमाप्त्यर्थं वेदोक्त गणपति प्रार्थनं करिष्ये ओम भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शान्तिः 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 ओम लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं कृतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचानवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं जिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वस्तस्तिष्ठति सर्वं जगदिदं त्वयि लजमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भो विरापो नलो निलोलभः त्वं चत्वारिवा अक्परानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवरों गणाधीन् पूर्वमुच्चार्य वर्णादीं सुतनन्तरम् अनुस्वारः परतरः अर्धे इन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निसर्गायत्री छन्दः श्रीमन्महागणपतिर्देवता ॐ गं गणपतये नमः
एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्बिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यारो प्रकृतेः पुरुषात् परम् एवं ध्यायते यो नित्यं स योगी योगिनां वरः। नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदनायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। प्रार्थनां समर्पयामि। ॐ नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः कुन्दनाय तुषीपते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाविदे क्षेत्राणां पतये नमो नमः सूताय हन्त्याजवनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तजे मारिवस्तिराजौषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दजते भक्तीनां पतये नमो नमः स्तवीताय तापते सत्त्वनां पतये नमः नमः सहमानाय व्याधिन आव्याधिनीनां पतये नमो नमः चतुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्ताजूलां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रिकाविभ्यो दिहागं सद्भ्यो मुष्णतां पतये नमो नमो शिवद्भ्यो नक्तञ्जरद्भ्यः प्रगन्तानां पतये नमो नमः उष्णीषिणे गिरिजनाय कुलञ्चानां पतये नमो नमः इषुवद्भ्यो तन्माविभ्यश्च ओ नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीदेभ्यश्च जानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रगुंहरेभ्यश्च वो नमो नमो गृच्छेभ्यो गृच्छपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्याय क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशुकृद्भ्यो धन्यकृद्भ्यश्च वो नमो नमो मृगजुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्दिने च व्युत्तकेराय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविविष्टाय च नमो मीढुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवेचाजिनाय च नमः शीघ्रजाय च शीभ्याय च नमः ऊर्व्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च तामसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आसुरथाय च नमः शूराय च भविन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्बिने च कवचने च नमः श्रुताय च श्रुतसेनाय च
नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो विषङ्गिणे तेषु धिमते च नमस्ते कृष्णे च वेतायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः कात्याय च दीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम एध्रजाय च नप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हरीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मजोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः शिप्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नम इरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षरणाय च नमः कवर्दिने च पुरस्तजे च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदय्याय च निवेष्भ्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सौर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमो बगुरबाणाय चाभिघ्रते च नम आक्षिदते च प्रक्षिदते च नमो वह्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्नत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः ओम शांति शांति शांति। ओम सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः प्राचीनामुखाकृति सहस्राणि सहस्रशोजे रुद्राधिभूम्यां तेषागुं सहस्रजो जले वसन्वारिणंवसि सम्वसदाशिवरुद्रानुं भूद्भुवस्वरोम् आवाहयामि आवाहित सम्वसदाशिवरुद्रानमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादारविन्दयोः पाद्यं पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयमाचमनीयं समर्पयामि स्नानं करिष्ये। ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते रुद्रमञ्जम उतोत इषवे नमः नमस्ते अस्तुधन्वने बाहुभ्यां तदे नमः यात इषुः शिवतमा शिवं बभूवते धनुः शिवा शरव्या जातवतजानो रुद्रवणजा याते रुद्रशिवा तनूरथोरा पापकाशनी तजानस्तनुवाशन्तमजा गिरिशन्ताभिटाकशीः यामिषं गिरिशन्तहस्ते विवर्षस्तवे शिवाङ्गिरित्रतां कुरुमाहि गुंसेः पुरुषं जगत् शिवे नवतसा त्वा गिरिशाच्छः वदामसि यथा नः सर्वमिज्जगदजक्ष्मकं सुबना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहेगश्च सर्वान् भजन् सर्वाश्च जातु धान्यः असो यस्ताम्रो अरुण उत बभ्रस्तु मङ्गलः ये ते वागं रुद्राभितो दिक्षुषिताः सहस्रशो वैशाखं फेण ईमहे असौ योगसत्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतादृशदृष्टो मृडजातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्सादोहन्तेभ्यो करन्नवः प्रमुञ्च धन्वनस्त्वबुभुजोटार्तिजोर्यां याश्च ते हस्त इषवः पराता भगवो वप अवतत्य धनुष्वगुं सहस्राक्षषदेषुधे निशीर्यशल्यानां मुखा शिवो न सुमना भव विद्यन्तनुः कपर्दिनो विशल्यो बाणवागुं उत अनेषन्नस्येषव आभुरस्तिरिषङ्गतिः याते हेतर्मीषुष्टमहस्ते बभूवते धनुः तजास्मान् विश्वतस्त्वमजक्ष्मजा परिभुजा नमस्ते अस्वायुधाजाना तदाज विष्णवे उभाभ्यामतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् मृणक्व विश्वतः अथो य इषुधिस्तभारे अस्मन्निधे हितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनाङ्गे दिशां च पतजे नमो नमो
वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्मिञ्जराय ऋषीपते पथीनां पतये नमो नमो वभ्रषाय विद्याधिरेन्दानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ति जगतां पतये नमो नमो रुद्राजातिताविने क्षेत्राणां पतये नमो नमः सूताय हन्ताय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजातकक्षाणां पतये नमो नमो भुवन्तदे वारिवस्वरायूषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दजदेवत्तीनां पतये नमो नमः कृष्णवेदाय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते पुष्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्ताजूनां पतये नमो नमो निचेनवे परिचरायारण्यानां पतये नमो नमः श्रृगाविभ्यो जिघागुंसभ्यो मुष्टदां पतये नमो नमो शिवभ्यो नक्सञ्जरभ्यः प्रयन्तानां पतये नमो नमः उष्णीषिणे गिरिचराजकुलञ्चानां पतये नमो नमः इषुमभ्यो धन्वाविभ्यस्तवो नमो नमः आतन्दानेभ्यः प्रतिदधानेभ्यस्तवो नमो नमः आयच्छद्भ्यो विसृतभ्यस्तवो नमो नमोऽस्यद्भ्यो विद्यद्भ्यस्तवो नमो नमः आसीनेभ्यश्च जानेभ्यस्तवो नमो नमः स्वपद्भ्यो जाग्रद्भ्यस्तवो नमो नमः तिष्ठद्भ्यो धावद्भ्यस्तवो नमो नमः सभाभ्यः सभापतिभ्यस्तवो नमो नमो अश्वेभ्योऽश्वपतिभ्यस्तवो नमः नम आव्याधिनीभ्यो विविध्यन्तेभ्यस्तवो नमो नम उगणाभ्यस्त्रिगुंहतेभ्यस्तवो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यस्तवो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च ओ नमो नमो रथिभ्यो रथेभ्यस्तवो नमो नमो रथेभ्यो रथपतिभ्यस्तवो नमो नमः सेनाभ्यस्तेनानिभ्यस्तवो नमो नमः क्षत्रभ्यः सङ्ग्रहेतभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यस्तवो नमो नमः कुलालेभ्यः कर्मारेभ्यस्तवो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यस्तवो नमो नमः इषकृभ्यो धन्वकृभ्यस्तवो नमो नमो मृगजुभ्यस्वनिभ्यस्तवो नमो नमश्वभ्यस्तपतिभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्पकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिलिष्टाय च नमो नीठुस्तमाय च सुमते च नमो अक्षस्वाय च वामनाय च नमो बृहते च वृषीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवेजाजिराय च नमः शीघ्रजाय च हेभ्याय च नमः ऊर्व्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परदाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आयुषेणाय च सुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्टवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गणे ते श्रुतिमते च नमस्तेक्ष्णे सवेचायुधने च नमः स्वायुधाय च सुदन्दने च नमः श्रुत्याय च पथ्याय च नमः कात्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च अर्च्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः एध्वजाय च तप्याय च नमो वात्याय च रेष्पृजाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय च नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः
आतार्याय च नाद्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरिण्याय च प्रपथ्याय च नमः किगुंफिराय च क्षरणाय च नमः कवर्धने च पुलस्तजे च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च दिवेष्ठ्याय च नमः स्वागुंभव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सौम्याय च नमः पर्ण्याय च पर्णसद्याय च नमोपगुरमाणाय च विघ्नते च नम आखिदते च प्रखिदते च नमो वह्किरिकेभ्यो देवानागुंहृतजेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्मुक्केभ्यो नम आनिर्हतेभ्यो नम आमीवक्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां आभेर्मारोभो येषां किञ्चनावत् या ते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तजानो मृडजीवसे इमागुं रुद्राय तपसे कवृद्ने क्षरद्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृते क्षरद्वीराय नमसा विधेवते यच्छन्दजोष्टमरुराजते पिता ततश्यामतमरुद्रप्रणीतौ मानो महान्तपुतमानो अर्भकं मान उक्षन्तपुतमान उक्षितं मानो वधेः पितरं बोतमातरं प्रजामानस्तनुवो रुद्ररीरिषः मानस्तोकेतरजयमान आयुषिवानो गोषुवानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधेर्हविष्पन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षरद्वीराय सुन्दमस्मे ते अस्तु रक्षा च नो अधिजदेव ब्रूह्यथा च नः शर्म यच्छद्विवरहाः सुहिश्रुतङ्गर्थुतञ्जुपानं मृगन्नभीमवहत्वमुग्रं मृडाचरित्रे रुद्रस्तमानो अन्यन्ते अस्मन्निपवन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तपरित्वेषस्य दुर्मतिरखाजोः अवस्थिता मघवद्भस्तनश्वमेध्यस्तोकायतनजाजमृळजा मीढुष्टमशिवतमशिवो न सुमना भव परमे वृक्ष आयुधं विधाजकृत्यं वसान आचरपिनाकं बिभ्रदाकहि विकिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकुम्भेतजोऽन्यमस्मन्निव पन्तुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशोजे रुद्राधिपुंयाम् तेषागुं सहस्रजोजने वधन्वारिर्मसि नमो रुद्रे अस्मिन्महत्यर्णवे अन्तरिक्षे भवाधि नीलग्रीवाशिधिकण्ठा सर्वाधः क्षमाददाः नीलग्रीवाशिधिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कवर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु विविधोजनान् ये पथां प्रतिरक्षित ऐलभृतायुविदः ये तीर्थानि प्रचरन्त शुकावन्तो ऋषङ्गिणः य एतावन्तश्च भूयागुं सप्तदिशो रुद्राविदस्थिरे तेषागुं सहस्रजोदने वसन्वारिन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिविजेषामन्नं वातो वर्षविषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्गास्तेभ्यो नमस्ते नो मृडजन्तु तेजं विष्णोजस्तनोद्वेष्टिनं वोजम्भेर्धामि हर नमः पार्वतीपतये हर हर महादेव त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिवबन्धनान् मृत्योर्मुक्षीयमामृतात् ये ते सहस्रभुजितं पाशा मृत्यो मृत्याय हन्तवे तान् यज्ञस्य माजजा सर्वानवयजामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवोम् महाभिषेकस्नानं समर्पयामि शिवं वस्त्राणि पीवसावसाते यवोरच्छिद्रामन्तवो सर्गाः अवातिरतमृतानि विश्वारतेन मित्रावृणाशदेथे वस्त्रयुग्मं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रदापरेत्तेर्यच्छरं पुरस्तात् आयुष्यमग्रं पदविञ्च शुभ्रं यज्ञोपवीतं बलमस्त्वेरः यज्ञोपवीतार्थे पुष्पाक्षरां समर्पयामि गन्धद्वारान्दुरादर्शानित्यपुष्टां गृहिणीं ईश्वरीं सर्वभूतानां तामिहोपदेश्यं गन्धान् धारयामि अर्चित प्रार्चित प्रियमेधासो अर्चित अर्चन्तपुत्रिका उदवर्णधृष्णच्युता अक्षतां समर्पयामि आजनेते प्राणिदूर्वारोहन्त पुष्पणीः तदाश्च पुण्डरीकाणि पुत्रस्य गृहा इमे पुष्पाणि च समर्पयामि नामपूजां करिष्ये
ओम वामाजी नमः ज्येष्ठाजी नमः रौद्री नमः काली नमः कलविकल्नी नमः बलविकल्नी नमः बलप्रमथन्नी नमः मनोन्मन्नी नमः नमस्ते पूजां समर्पयामि। ओं नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः। सुवर्णपीठं कल्पयामि स्वात्मसमस्तवजं शुद्धं तामद्य परमेश्वर अरण्याविभाव्याशं मूर्त्या भावाह्याम्यहम्। ओं भूर्भुवस्वरों सशक्तिसाङ्गसायुधसवाहर सपरिवार सर्वालङ्कारभूषित श्री साम्बसदाशिवोत्तरैरवं भूर्भुवस्वरों आवाहयामि। आवाहितो भव समस्थापितो भव सन्निहितो भव सन्निर्धो भव अवगुण्ठितो भव अमृतीकरणो भव व्यामतो भव प्रसन्नव्रतो भव क्षमस्वा सान्निध्यं गुरु। ओं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। इदमर्घ्यमिदमर्घ्यं वामदेवऋषिः पङ्कजश्चन्दः सदाशिवरुद्रो देवता बिभ्रद्दोर्भ्यकुठारं मृगमभजमनौ सुप्रसन्नो महेशः नानालङ्कारदीप्तं सरसिदनिलजो व्याघ्रजन्मात्तवासाः ध्येयो मुक्तापरागामृतरसकलिता त्रिप्रभः पञ्चवक्त्रः त्र्यक्षः कोटिरकोटिघटिततुहिनरोच्चकलोत्तुङ्गमौलिः। लं पृथिव्यात् प्रणेर्मगन्धं प्यामि आकाशात् प्रणेम पुष्पं प्यामि यं वायुवात् प्रणेम धूपं प्यामि क्षममृतात् प्रणेमहानिवेद्यं प्यामि संसोमात् प्रणेम ताम्बूलं समर्पयामि। गन्धारि पञ्चोपचारि सम्पूज्य सकलाराधनैस्वर्तितमस्तु। द्वादशनामपूजां करिष्ये। ओं महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनासनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः। द्वादशनामपूजां समर्पयामि। महागणाधीश्वराय नमः श्री साम्बसदाशिवरुद्राय नमः। ध्यानम् आवाहनं पाद्यम् अर्घ्यम् आचमनं स्नानमस्त्रो धूपमाघ्रापयामि। वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि। साज्यं त्रिवर्धनयुक्तं वह्निदायोजितं मया दीपं ग्रहाण देवेशा त्रैलोक्यमिरापः बुद्धिपुत्रातवेदोभक्तिर्सम्भव अशोकश्च मह्यमावः जीवनं च दिशो दिश दीपं दर्शयामि। विश्वामित्र ऋषिः गायत्री छन्दस्विदा देवता तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ठम् अमृती भव सत्यं त्वत्तेन परिषिञ्चामि। महागणाधीश्वराय नमः साम्बसदाशिवमूर्तये महानैवेद्यार्थैदं नालिकेरखण्डं च कदलीफलं च महानैवेद्यं निवेदयामि। तत्सदमृतमस्तु अमृतोपस्रमसि स्वाहा। ओं प्राणाय स्वाहा ओं अपानाय स्वाहा ओं यानाय स्वाहा ओं उदानाय स्वाहा ओं समानाय स्वाहा ओं ब्रह्मणे स्वाहा। कृपया प्रेरह्यतां मध्ये मध्ये मृतपानीं समर्पयामि। साम्बसदाशिवमूर्तये नमः महागणाधीश्वराय नमः समर्पितनालिकेरखण्डं च कदलीफलं च महानैवेद्यं विसर्जयामि। चण्डेश्वराय नमः कुम्भोदराय नमः तृप्तिरस्तु। अधिक पुण्यफलप्राप्त्यर्थे वेदोक्त मंगलनीराजने विनियोगः। ओं ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम्। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः। पापदेवाय नमो अज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः स्नानाय नमो बलविकरणाय नमो बलाय नमो बलप्रवधाय नमः सर्वभूतगमनाय नमो भोङ्गनाय नमः। अघोरेभ्यो घोरेभ्यो घोरघोरधनेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अष्टभूतेभ्यः पुरुषाय विद्महे महादेवाय धीमहि तन्नो प्रचोदयात्। ईशानस्सर्वविज्ञानामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा जीवो मे अस्तु सदाशिवो। ओं सहस्राणि सहस्रनामास्तवशततः सहस्राणि सहस्रतोऽर्प्राणभूम्याम् एषागं सहस्रतोऽर्प्राणभूम्याम् हस्तन्नहत्तरणदयन्तरिक्षे भ्राधि ीरग्रीवाश्रीगन्धारन्द्रापश्लाः ते लक्ष्ये अनेग्रीवाविलोहिताः ते भूतारापतिरमणोभिषिकाभक्तप्रभुरः ते अन्यैर्भ्यन्तिपात्रैकप्रबोधिनाः ते पथान्तभिरक्षिरतिरवनाग्रः ते तीर्थानुप्रबन्धुषावन्तोरुषण्यः अधीनामन्तष्टभूयागुंसच्चिदुरो रुद्राविदस्थिरे तेषागं सहस्रजोतनैर्धन्वार्मसि नवोर्ग्रे भोजे पृथिव्यायेन्दरिक्षे ये द्विगेषां नम्मातो दक्षिणा
दश प्रतीचीर्दशोदीचीर्दशोर्द्वास्तेभ्यो नमस्ते नो प्रजन्ते विष्णो यश्च नोद्वेष्टितं भोजम्भेर्धामि मङ्गलनीराजदीपं दर्शयामि। ॐ गणानान्त्वा गणपतिगुं भवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः श्रीविघ्नेश्वराय नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामकामाय बह्यं कामेश्वरो वै श्रवणो दधातु कुबेराज वै श्रवणाय महाराजाय नमः। पर्याप्त्या अनन्तराजाय सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्ति सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जजति यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रगतलेनस्य यः परः स महेश्वरः। सां सदाशिवमूर्तये नमः। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। यानि कानि च पापानि धर्मान्तर्गतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्मात्मा पापात्मा पापसम्भवः राशिवां कृपजादेव शरणागतवत्सल। प्रदक्षिणनमस्कारादिसर्गोपचारपूजाः समर्पयामि। पश्चात् प्रसन्नपूजां करिष्ये। ओं महादेवाय नमः, महेश्वराय नमः, शङ्कराय नमः, वृषभध्वजाय नमः, कृत्तिवासने नमः, कामाङ्गनासनाय नमः, देवदेवेशाय नमः, श्रीकण्ठाय नमः, हराय नमः, पार्वतीपतये नमः, रुद्राय नमः, शिवाय नमः। प्रसन्नपूजां समर्पयामि। प्रसन्नार्घ्यं समर्पयामि। सुमुखाय नमः, एकदन्ताय नमः, कपिलाय नमः, गजकर्णकाय नमः, लम्बोदराय नमः, विकटाय नमः, विघ्नराजाय नमः, गणाधिपाय नमः, धूम्रकेतवे नमः, गणाध्यक्षाय नमः, फालचन्द्राय नमः, गजाननाय नमः, महागणपतये नमः। प्रसन्नपूजां प्रसन्नार्घ्यं समर्पयामि। यस्य स्मृत्याजनामोक्त्या पूजायज्ञक्रियादिषु यूनं सम्पूर्णतां याति सिद्ध्यो वन्देतमच्युताम्। इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनसा वाचा कर्मणास्ताभ्यां पद्भ्यामुदरेण शिष्टा यस्मृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु। कायेन वाचा रसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं वरस्मि सदाशिवायेति समर्पयामि। अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरः प्रीयतां तत्सद्ब्रह्मार्पणमस्तु। स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं देहमारोग्यं देहि मे परमेश्वर। ॐ इडादे बहोर्मनुर्यज्जनेर्बृहस्पतिरुक्था मदानिशगुं सृषद्विश्वे देवासु उक्तवाचः पृथिवीमातर्मावाहिकं सेर्मधुपनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुपदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुवदन्तु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।